ततो सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्यायुगधारिणे नमः यन्मण्डलम् दीप्तिकरम् विशालम् रत्नप्रभम् तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणम् च पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् देवगणैः सुपूजितम् विप्रैस्तुतम् भावनमुक्तिकोविदम् तम् देवदेवम् प्रणमामि सूर्यम् पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् ज्ञानघनम् त्वगम्यम् त्रैलोक्यपूज्यम् त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपम् पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् गूढमतिप्रबोधम् धर्मस्य वृद्धिम् कुरुते जनानाम् यत्सर्वपापक्षयकारणम् च पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् व्याधिविनाशलक्षम् यर्ग्यदुःसामसु सम्प्रगीतम् प्रकाशितम् येन च भूर्भुवः स्वः पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषाम् च सङ्घाः पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् सर्वजनैश्च पूजितम् ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपम् पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् विष्णुचतुर्मुखाख्यम् यदक्षरम् पापहरम् जनानाम् यत्कालकल्पक्षयकारणम् च पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् विश्वसृजम् प्रसिद्धम् उत्पत्तिदक्षप्रलयप्रगल्भम् यस्मिन् जगत्संहरतेऽखिलम् च पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् सर्वगतस्य विष्णोः आत्मा परम् धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपथानुगम्यम् पुनातु माम् दत्स विदुर्वरेण्यम् यन्मण्डलम् वेदविदोपगीतम् यद्योगिनाय योगपथानुगम्यम् तत्सर्ववेद्यम् प्रणमामि सूर्यम् पुनातु माम् दत्स विदुर्वरेण्यम् सूर्यमण्डलसुस्तोत्रम् यः पठेत् सततम् नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम्।